मम नाम श्याम सिंह। संस्कृतं प्रार्थना अस्ति। अतिशोभनम् एकं संस्कृतं मन्त्रं श्रावयतु। सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधेतमस्तु मा विद्विषावहै। एषा प्रार्थना मन्त्रं नाम एषा यजुर्वेदस्य मन्त्रम् अस्ति। अस्माकं प्रार्थना अस्ति। अस्य अर्थ ईश्वरं वयं सह रक्षा कुरु, वयं सह पोषणं कर्तव्यं, वयं सह विरोचित कार्यं कर्तव्यं, वयं कोऽपि सह न द्वेषं कर्तव्यम्। अर्थात वयं कार्य सह करणीयम्। एतत् शोभनम्। धन्यवादम्।